अथाशीतितमः सर्गः। मकराक्षम् हतम् श्रुत्वा रावणः समितिञ्जयः रोषेण महताविष्टो दन्तान् कटकटाय्य च कुपितश्च तदा तत्र किम् कार्यमिति चिन्तयन् आदिदेशाथ संक्रुद्धो रणायेन्द्रजितम् सुतम् जहि वीरमहावीर्यौ भ्रातरौ रामलक्ष्मणौ अदृश्यो दृश्यमानो वा सर्वथा त्वम् बलाधिकः त्वमप्रतिमकर्माणमिन्द्रम् जयसि संयुगे किम् पुनर्मानुषौ दृष्ट्वा न वधिष्यसि संयुगे तथोक्तो राक्षसेन्द्रेण प्रतिगृह्य पितुर्वचः यज्ञभूमौ स विधिवत्पावकम् जुहुवेन्द्रजित् जुह्वतश्चापि तत्राग्निम् रक्तोष्णीषधरा स्त्रियः आजग्मुस्तत्र सम्भ्रान्ता राक्षस्यो यत्र रावणिः शस्त्राणि शरपत्राणि समिधोऽथ बिभीतकाः लोहितानि च वासांसि स्रुवम् कार्ष्णायसम् तथा सर्वतोऽग्निम् समास्तीर्य शरपत्रैः सतोमरैः छागस्य सर्वकृष्णस्य गलम् जग्राह जीवतः सकृद्धोमसमिद्धस्य विधूमस्य महार्चिषः बभूवुस्तानि लिङ्गानि विजयम् दर्शयन्ति च प्रदक्षिणावर्तशिखस्तप्तहाटकसन्निभः हविस्तत्प्रतिजग्राह पावकः स्वयमुत्थितः हुत्वाग्निम् तर्पयित्वाथ देवदानवराक्षसान् आरुरोहरथः श्रेष्ठमन्तर्धानगतम् शुभम् सवाजिभिश्चतुर्भिस्तु बाणैस्तु निशितैर्युतः आरोपितमहाचापः शुशुभे स्यन्दनोत्तमः जाज्वल्यमानो वपुषा तपनीयपरिच्छदः मृगैश्चन्द्रार्धचन्द्रैश्च सरथः समलङ्कृतः जाम्बूनदमहाकम्बुर्दीप्तपावकसन्निभः बभूवेन्द्रजितः केतुर्वैदूर्यसमलङ्कृतः तेन चादित्यकल्पेन ब्रह्मास्त्रेण च पालितः स बभूव दुराधर्षो रावणिः सुमहाबलः सोऽभिनिर्याय नगरादिन्द्रजित्समितिञ्जयः हुत्वाग्निम् राक्षसैर्मन्त्रैरन्तर्धानगतो ब्रवीत् अद्य हत्वारणे यौतौ मिथ्या प्रव्रजितौ वने जयम् पित्रे प्रदास्यामि रावणाय रणेऽधिकम् अद्य निर्वाणरामुर्वीम् हत्वा रामम् च लक्ष्मणम् करिष्ये परमाम् प्रीतिमित्युक्त्वान्तरधीयत आपपाताथ संक्रुद्धो दशग्रीवेण चोदितः तीक्ष्णकार्मुकनाराचैस्तीक्ष्णस्तिन्द्ररिपूरणे सददर्श महावीर्यौ नागौ त्रिशिरसाविव सृजन्ताविषुजालानि वीरौ वानरमध्यगौ इमौ ताविति सञ्चिन्त्य सज्यम् कृत्वा च कार्मुकम् सन्ततानेषु धाराभिः पर्जन्य इव वृष्टिमान् स तु वैहाय सरथो युधितौ रामलक्ष्मणौ अचक्षुर्विषये तिष्ठन् विव्याधनिशितैः शरैः तौ तस्य शरवेगेन परीतौ रामलक्ष्मणौ धनुषी सशरे कृत्वा दिव्यमस्त्रम् प्रचक्रतुः प्रच्छादयन्तौ गगनम् शरजालैर्महाबलौ तमस्त्रैः सूर्यसङ्काशैर्नैव पस्पर्शतुः शरैः स हि धूमान्धकारम् च चक्रे प्रच्छादयन्नभः दिशश्चान्तर्दधे श्रीमान्नीहारतमसावृताः नैव ज्यातलनिर्घोषो न च नेमिखुरस्वनः शुश्रुवे चरतस्तस्य न च रूपम् प्रकाशते घनान्धकारे तिमिरे शिलावर्षमिवाद्भुतम् समवर्षमहाबाहुर्नाराचशरवृष्टिभिः स रामम् सूर्यसङ्काशैः शरैर्दत्तवरैर्भृशम् विव्याधसमरे क्रुद्धः सर्वगात्रेषु रावणिः तौ हन्यमानौ नाराचैर्धाराभिरिव पर्वतौ हेमपुङ्खान्नरव्याघ्रौ तिग्मान्मुमुचतुः शरान् अन्तरिक्षे समासाद्य रावणिम् कङ्कपत्रिणः निकृत्य पतगा भूमौ पेतुस्ते शोणिताप्लुताः अतिमात्रम् शरौघेण दीप्यमानौ नरोत्तमौ तानि शून्पततो भल्लैरनेकैर्विचकर्ततुः यतो हि ददृशा ते तौ शरान्निपतिताञ्छितान्
ततस्तुतौ दाशरथी ससृजातेऽस्त्रमुत्तमम् रावणिस्तु दिशः सर्वा रथेनातिरथोपतत् विव्याधतौ दाशरथी लघ्वस्त्रो निशितैः शरैः तेनातिविद्धौ तौ वीरौ रुक्मपुङ्खैः सुसंहतैः बभूवतुर्दाशरथी पुष्पिताविव किंशुकौ नास्य वेगगतिम् कश्चिन्न च रूपम् धनुःशरान् न चास्य विदितम् किञ्चित् सूर्यस्येवाभ्रसम्प्लवे तेन विद्धाश्च हरयो निहताश्च गतासवः बभूवुः शतशस्तत्र पतिता धरणीतले लक्ष्मणस्तु ततः क्रुद्धो भ्रातरम् वाक्यमब्रवीत् ब्राह्ममस्त्रम् प्रयोक्ष्यामि वधार्थम् सर्वरक्षसाम् तमुवाच ततो रामो लक्ष्मणम् शुभलक्षणम् नैकस्य हेतो रक्षांसि पृथिव्याम् हन्तुमर्हसि अयुध्यमानम् प्रच्छन्नम् प्राञ्जलिम् शरणागतम् पलायमानम् मत्तम् वा न हन्तुम् त्वमिहार्हसि तस्यैव तु वधेयत्नम् करिष्यामि महाभुजा आदेक्ष्यामो महावेगानस्त्राणाशी विशोपमान् तमेनम् मायिनम् क्षुद्रमन्तर्हितरथम् बलात् राक्षसम् निहनिष्यन्ति दृष्ट्वा वानरयूथपाः यद्येष भूमिम् विशते दिवम् वा रसातलम् वापि नभस्तलम् वा एवम् विगूढोऽपि ममास्त्रदग्धः पतिष्यते भूमितले गतासुः इत्येवमुक्त्वा वचनम् महार्थम् रघुप्रवीरः प्लवगर्षभैर्वृतः वधाय रौद्रस्य नृशंसकर्मणस्तदा महात्मा त्वरितम् निरीक्षते इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 80तमः सर्गः।